श्री तुलसी विवाह मंगल अष्टकम्। ॐ श्रीमत्पङ्कजविष्टरो हरिहरो वायुर्महेन्द्रो नलः चन्द्रो भास्करवित्तपालवरुणो प्रताधिपादिग्रहा प्रद्युम्नो नलकूबरो सुरगजः चिन्तामणिः कौस्तुभः स्वामी शक्तिधरश्च लाङ्गलधरः कुर्वन्तु वो मङ्गलम्। गंगा गोमति गोपतिर्गणपतिः गोविंद गोवर्धनो गीता गोमय गोरजो गिरिसुता गंगाधरो गौतमः गायत्री गरुडो गदाधर गया गंभीर गोदावरी गंधर्वग्रह गोप गोकुलधरा कुर्वन्तु नो मङ्गलम्। नेत्राणां त्रितयं महत्पशुपतिः अग्नेस्तुपादत्रयं तत्तद्विष्णुपदत्रयं त्रिभुवने ख्यातं चरामत्रयं गंगा वाहपथत्रयं सुविमलं वेदत्रयं ब्रह्माण्डयं सन्ध्यानां त्रितयं द्विजैरभिमतं कुर्वन्तु नो मङ्गलम्। वाल्मीकिः सनकः सनन्दनमुनिः व्यासो वसिष्ठो भृगुः जाबालिद्यमदग्निरत्रिजनको गर्गो गिरा गौतमः मान्धाता भरतो नृपश्च सगरो धन्यो दिलीपो नलः पुण्यो धर्मसुतो ययाति नहुषो कुर्वन्तु वो मङ्गलम्। गौरी श्रीकुलदेवता च सुभगा कद्रुसुपर्णार्शिवः सावित्री च सरस्वती च सुरभिः सत्यव्रता रुन्धती स्वाहा जाम्बवती च रुक्मभगिनी दुःस्वप्नविध्वंसिनी वेला चाम्बुनिधे समी नमकरा कुर्वन्तु वो मङ्गलम्। लक्ष्मीः कौस्तुभपारिजातकसुरा धन्वन्तरिश्चन्द्रमा गावः कामदुधा सुरेश्वरगजो रम्भादिदेवाङ्गनाः अश्वः सप्तमुखः सुधाहरिधुनः शङ्खो विषं चाम्बुधे रत्नानीतिचतुर्दशः प्रतिदिनं कुर्वन्तु नो मङ्गलम्। ब्रह्मा वेदपतिः शिवः पशुपतिः सूर्यो ग्रहाणां पतिः शुक्रो देवपति नलो नरपतिः स्कन्दश्च सेनापतिः विष्णुर्यज्ञपतिर्यमः पितृपतिः तारापतिश्चन्द्रमा इत्येते पतयः सुपूर्णसहिताः
कुर्वन्तु वो मङ्गलम्। ॐ श्रीमत्पङ्कजविष्टरो हरिहरो वायुर्महेन्द्रो नलः चन्द्रो भास्करवित्तपालवरुणो प्रताधिपादिग्रहा प्रद्युम्नो नलकूबरो सुरगजः चिन्तामणिः कौस्तुभः स्वामी शक्तिधरश्च लाङ्गलधरः कुर्वन्तु वो मङ्गलम्। गङ्गा गोमति गोपतिर्गणपतिः गोविन्द गोवर्धनो गीता गोमय गोरजो गिरिसुता गंगाधरो गौतमः गायत्री गरुडो गदाधर गया गंभीर गोदावरी गंधर्वग्रह गोप गोकुलधरा कुर्वन्तु नो मङ्गलम्। नेत्राणां त्रितयं महत्पशुपतिः अग्नेस्तुपादत्रयं तत्तद्विष्णुपदत्रयं त्रिभुवने ख्यातं चरामत्रयं गंगा वाहपथत्रयं सुविमलं वेदत्रयं ब्रह्माण्डयं सन्ध्यानां त्रितयं द्विजैरभिमतं कुर्वन्तु नो मङ्गलम्। वाल्मीकिः सनकः सनन्दनमुनिः व्यासो वसिष्ठो भृगुः जाबालिद्यमदग्निरत्रिजनको गर्गो गिरा गौतमः मान्धाता भरतो नृपश्च सगरो धन्यो दिलीपो नलः पुण्यो धर्मसुतो ययाति नहुषो कुर्वन्तु वो मङ्गलम्। गौरी श्रीकुलदेवता च सुभगा कद्रुसुपर्णार्शिवः सावित्री च सरस्वती च सुरभिः सत्यव्रता रुन्धती स्वाहा जाम्बवती च रुक्मभगिनी दुःस्वप्नविध्वंसिनी वेला चाम्बुनिधे समी नमकरा कुर्वन्तु वो मङ्गलम्। लक्ष्मीः कौस्तुभपारिजातकसुरा धन्वन्तरिश्चन्द्रमा गावः कामदुधा सुरेश्वरगजो रम्भादिदेवाङ्गनाः अश्वः सप्तमुखः सुधाहरिधुनः शङ्खो विषं चाम्बुधे रत्नानीतिचतुर्दशः प्रतिदिनं कुर्वन्तु नो मङ्गलम्। ब्रह्मा वेदपतिः शिवः पशुपतिः सूर्यो ग्रहाणां पतिः शुक्रो देवपति नलो नरपतिः स्कन्दश्च सेनापतिः विष्णुर्यज्ञपतिर्यमः पितृपतिः तारापतिश्चन्द्रमा इत्येते पतयः सुपूर्णसहिताः
कुर्वन्तु वो मङ्गलम्। ॐ श्रीमत्पङ्कजविष्टरो हरिहरो वायुर्महेन्द्रो नलः चन्द्रो भास्करवित्तपालवरुणो प्रताधिपादिग्रहा प्रद्युम्नो नलकूबरो सुरगजः चिन्तामणिः कौस्तुभः स्वामी शक्तिधरश्च लाङ्गलधरः कुर्वन्तु वो मङ्गलम्। गङ्गा गोमति गोपतिर्गणपतिः गोविन्द गोवर्धनो गीता गोमय गोरजो गिरिसुता गंगाधरो गौतमः गायत्री गरुडो गदाधर गया गंभीर गोदावरी गंधर्वग्रह गोप गोकुलधरा कुर्वन्तु नो मङ्गलम्। नेत्राणां त्रितयं महत्पशुपतिः अग्नेस्तुपादत्रयं तत्तद्विष्णुपदत्रयं त्रिभुवने ख्यातं चरामत्रयं गंगा वाहपथत्रयं सुविमलं वेदत्रयं ब्रह्माण्डयं सन्ध्यानां त्रितयं द्विजैरभिमतं कुर्वन्तु नो मङ्गलम्। वाल्मीकिः सनकः सनन्दनमुनिः व्यासो वसिष्ठो भृगुः जाबालिद्यमदग्निरत्रिजनको गर्गो गिरा गौतमः मान्धाता भरतो नृपश्च सगरो धन्यो दिलीपो नलः पुण्यो धर्मसुतो ययाति नहुषो कुर्वन्तु वो मङ्गलम्। गौरी श्रीकुलदेवता च सुभगा कद्रुसुपर्णार्शिवः सावित्री च सरस्वती च सुरभिः सत्यव्रता रुन्धती स्वाहा जाम्बवती च रुक्मभगिनी दुःस्वप्नविध्वंसिनी वेला चाम्बुनिधे समी नमकरा कुर्वन्तु वो मङ्गलम्। लक्ष्मीः कौस्तुभपारिजातकसुरा धन्वन्तरिश्चन्द्रमा गावः कामदुधा सुरेश्वरगजो रम्भादिदेवाङ्गनाः अश्वः सप्तमुखः सुधाहरिधुनः शङ्खो विषं चाम्बुधे रत्नानीतिचतुर्दशः प्रतिदिनं कुर्वन्तु नो मङ्गलम्। ब्रह्मा वेदपतिः शिवः पशुपतिः सूर्यो ग्रहाणां पतिः शुक्रो देवपति नलो नरपतिः स्कन्दश्च सेनापतिः विष्णुर्यज्ञपतिर्यमः पितृपतिः तारापतिश्चन्द्रमा इत्येते पतयः सुपूर्णसहिताः
कुर्वन्तु वो मङ्गलम्। ॐ श्रीमत्पङ्कजविष्टरो हरिहरो वायुर्महेन्द्रो नलः चन्द्रो भास्करवित्तपालवरुणो प्रताधिपादिग्रहा प्रद्युम्नो नलकूबरो सुरगजः चिन्तामणिः कौस्तुभः स्वामी शक्तिधरश्च लाङ्गलधरः कुर्वन्तु वो मङ्गलम्। गङ्गा गोमति गोपतिर्गणपतिः गोविन्द गोवर्धनो गीता गोमय गोरजो गिरिसुता गंगाधरो गौतमः गायत्री गरुडो गदाधर गया गंभीर गोदावरी गंधर्वग्रह गोप गोकुलधरा कुर्वन्तु नो मङ्गलम्। नेत्राणां त्रितयं महत्पशुपतिः अग्नेस्तुपादत्रयं तत्तद्विष्णुपदत्रयं त्रिभुवने ख्यातं चरामत्रयम्। गंगा वाहपथत्रयं सुविमलं वेदत्रयं ब्रह्माण्डयम् सन्ध्यानां त्रितयं द्विजैरभिमतं कुर्वन्तु नो मङ्गलम्। वाल्मीकिः सनकः सनन्दनमुनिः व्यासो वसिष्ठो भृगुः जाबालिद्यमदग्निरत्रिजनको गर्गो गिरा गौतमः मान्धाता भरतो नृपश्च सगरो धन्यो दिलीपो नलः पुण्यो धर्मसुतो ययाति नहुषो कुर्वन्तु वो मङ्गलम्। गौरी श्रीकुलदेवता च सुभगा कद्रुसुपर्णा शिवः सावित्री च सरस्वती च सुरभिः सत्यव्रता रुन्धती स्वाहा जाम्बवती च रुक्मभगिनी दुःस्वप्नविध्वंसिनी वेला चाम्बुनिधे समी नमकरा कुर्वन्तु वो मङ्गलम्। लक्ष्मीः कौस्तुभपारिजातकसुरा धन्वन्तरिश्चन्द्रमा गावः कामदुधा सुरेश्वरगजो रम्भादिदेवाङ्गनाः अश्वः सप्तमुखः सुधाहरिधुनः शङ्खो विषं चाम्बुधे रत्नानीतिचतुर्दशः प्रतिदिनं कुर्वन्तु नो मङ्गलम्। ब्रह्मा वेदपतिः शिवः पशुपतिः सूर्यो ग्रहाणां पतिः शुक्रो देवपति नलो नरपतिः स्कन्दश्च सेनापतिः विष्णुर्यज्ञपतिर्यमः पितृपतिः तारापतिश्चन्द्रमा इत्येते पतयः सुपूर्णसहिताः
कुर्वन्तु वो मङ्गलम्। ॐ श्रीमत्पङ्कजविष्टरो हरिहरो वायुर्महेन्द्रो नलः चन्द्रो भास्करवित्तपालवरुणो प्रताधिपादिग्रहा प्रद्युम्नो नलकूबरो सुरगजः चिन्तामणिः कौस्तुभः स्वामी शक्तिधरश्च लाङ्गलधरः कुर्वन्तु वो मङ्गलम्। गङ्गा गोमति गोपतिर्गणपतिः गोविन्द गोवर्धनो गीता गोमय गोरजो गिरिसुता गंगाधरो गौतमः गायत्री गरुडो गदाधर गया गंभीर गोदावरी गंधर्वग्रह गोप गोकुलधरा कुर्वन्तु नो मङ्गलम्। नेत्राणां त्रितयं महत्पशुपतिः अग्नेस्तुपादत्रयं तत्तद्विष्णुपदत्रयं त्रिभुवने ख्यातं चरामत्रयं गंगा वाहपथत्रयं सुविमलं वेदत्रयं ब्रह्माण्डयं सन्ध्यानां त्रितयं द्विजैरभिमतं कुर्वन्तु नो मङ्गलम्। वाल्मीकिः सनकः सनन्दनमुनिः व्यासो वसिष्ठो भृगुः जाबालिद्यमदग्निरत्रिजनको गर्गो गिरा गौतमः मान्धाता भरतो नृपश्च सगरो धन्यो दिलीपो नलः पुण्यो धर्मसुतो ययाति नहुषो कुर्वन्तु वो मङ्गलम्। गौरी श्रीकुलदेवता च सुभगा कद्रुसुपर्णा शिवः सावित्री च सरस्वती च सुरभिः सत्यव्रता रुन्धती स्वाहा जाम्बवती च रुक्मभगिनी दुःस्वप्नविध्वंसिनी वेला चाम्बुनिधे समी नमकरा कुर्वन्तु वो मङ्गलम्। लक्ष्मीः कौस्तुभपारिजातकसुरा धन्वन्तरिश्चन्द्रमा गावः कामदुधा सुरेश्वरगजो रम्भादिदेवाङ्गनाः अश्वः सप्तमुखः सुधाहरिधुनः शङ्खो विषं चाम्बुधे रत्नानीतिचतुर्दशः प्रतिदिनं कुर्वन्तु नो मङ्गलम्। ब्रह्मा वेदपतिः शिवः पशुपतिः सूर्यो ग्रहाणां पतिः शुक्रो देवपति नलो नरपतिः स्कन्दश्च सेनापतिः विष्णुर्यज्ञपतिर्यमः पितृपतिः तारापतिश्चन्द्रमा इत्येते पतयः सुपूर्णसहिताः
कुर्वन्तु वो मङ्गलम्।